ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभ्रुविजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते कण्ड्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तावत् कण्ड्वादिभ्यो यक् इति सूत्रं पठितम्। एभ्यः धातुभ्यः नित्यं यक् स्यात् स्वार्थे। ततः नाम एभ्यः धातुभ्यः इत्युक्तं, नाम धातुभ्यः इति कुतः उच्यते चेत् प्रातिपदिकेभ्यः मा भूत्। नाम कण्ड्वादिगणे ये शब्दाः पठ्यन्ते तेषां प्रातिपदिकत्वमपि भवति। प्रातिपदिकेभ्यः तु न भवेत् इति उच्यते। अतः द्विधा हि कण्ड्वादयः धातवः प्रातिपदिकानि च इति भाष्यं पुरस्कृत्य सिद्धान्तः उक्तः। ततः कण्डूयगात्रविघर्षणे इत्यस्य कण्डूयति कण्डूयते इति रूपाणि इत्यादीनि रूपाणि साधितानि। ततः मन्तु अपराधे रोषे इत्येके मन्तूयति इति इत्यादीनि रूपाणि दृष्टानि। चन्द्रस्तु ञतमाः तन्मते मतूयते इत्यादीन्यपि रूपाणि भवन्ति। ततः वल्गुपूजामाधुर्ययोः वल्गूयति इत्यादीनि रूपाणि। ततः असु उपतापे इति उदित्वेन, असु इति उकारान्तत्वेन, असून्य इति ऊकारान्तत्वेन च मतभेदेन एषः धातुः पठितः। अस्यति असूयति असूयते इत्यादीनि रूपाणि दृष्टानि। ततः लेट् लोट् धौर्त्ये पूर्वभावे स्वप्ने च एतद्धातुद्वयं भवति त्रिषु अर्थेषु। एतयोः अपि रूपाणि सर्वाणि उक्तानि। दीप्तौ अपि एतौ भवतः इति केचन कथयन्ति। ततः तदेव मूले लेट्यति लेटिता लोट्यति लोटिता इत्यादीनि रूपाणि पुरस्कृत्य सर्वाणि रूपाणि उक्तानि। ततः लेला दीप्तौ इति अपि इति धातुः, अस्य धातोः रूपाणि पठितानि। ततः इरस् इर्ज् इरञ् ईर्ष्यायाम् इति त्रयः धातवः पठितः। एतेषु इरस् इरज् इति धातुद्वयस्य एव रूपाणि गतपाठे उक्तानि सन्ति। इरञ् इति धातोस्तु रूपाणि वक्तव्यानि सन्ति। एवं खलु? गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। द्विधा हीति एतच्च भाष्ये स्पष्टं तेन कण्डूरित्याद्यविगृहीतरूपसिद्धिः लेटितेति यस्य हलः इति यलोपः इति एतावत् पर्यन्तः व्याख्यायाः भागः अपि पठितः। एतावान् विशेषः गते पाठे प्रवृत्तः। अयम् अस्मत्क्रमे कण्ड्वादिप्रकरणस्य प्रथमः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे तिङन्ते कण्ड्वादिप्रकरणस्यास्य द्वितीयः पाठः आरब्धो भवति। तत्र अग्रे पठनीयमस्ति। मूले उच्यते हलि च इति दीर्घः। नाम ईरञ् इति अस्ति खलु, सः ञत् अस्ति, अदित् अपि अस्ति। नाम अकारस्यापि इति संज्ञा भवति। इर् इत्येव अवशिष्यते। इर् कण्ड्वादिभ्यो यक् इत्यनेन यक् भवति इर् या। ततः हलि च इत्यनेन दीर्घः भवति ईर् य इति जायते। ञत् अस्ति, अतः परस्मैपदपक्षे अपि रूपाणि आत्मनेपदपक्षे अपि रूपाणि भवन्ति इति कृत्वा मूले ईर्यति ईर्यते इति द्विविधानि रूपाणि दृश्यन्ते। रूपाणि वदामः लटि परस्मैपदपक्षे। ईर्यति ईर्यतः ईर्यन्ति ईर्यसि ईर्यथः ईर्यथ ईर्यामि ईर्यावः ईर्यामः आत्मनेपदपक्षे। ईर्यते ईर्येते ईर्यन्ते ईर्यसे ईर्येथे ईर्यध्वे ईर्ये ईर्यावहे ईर्यामहे। ततः लिटि परस्मैपदपक्षे
यस्य हलः इत्यविस्मर्तव्यम्। ईराञ्चकार ईराञ्चक्रतुः ईराञ्चक्रुः ईराञ्चकर्थ ईराञ्चक्रतुः ईराञ्चक्र ईराञ्चकार ईराञ्चकर ईराञ्चकृव ईराञ्चकृम। भुविरिटि ईरां बभूव ईरां बभूवतुः ईरां बभूवुः ईरां बभूविध ईरां बभूवथुः ईरां बभूव ईरां बभूव ईरां बभूविव ईरां बभूविम। ततः असिलिटि ईरामास ईरामासतुः ईरामासुः ईरामासिथ ईरामासथुः ईरामास ईरामास ईरामासिव ईरामासिम। आत्मनेपदपक्षे ईराञ्चक्रे ईराञ्चक्राते ईराञ्चक्रिरे ईराञ्चक्रिषे ईराञ्चक्राथे ईराञ्चक्रिड्वे ईराञ्चक्रे ईराञ्चकृवहे ईराञ्चकृमहे। लुटि परस्मैपदपक्षे ईरिता ईरितारौ ईरितारः ईरितासि ईरितास्थः ईरितास्थ ईरितास्मि ईरितास्वः ईरितास्मः। आत्मनेपदपक्षे ईरिता ईरितारौ ईरितारः ईरितासे ईरितासाथे ईरिताद्वे ईरिताहे ईरितास्वहे ईरितास्महे। ततः लृटि परस्मैपदपक्षे ईरिष्यति ईरिष्यतः ईरिष्यन्ति ईरिष्यसि ईरिष्यत्थः ईरिष्यथ ईरिष्यामि ईरिष्यावः ईरिष्यामः। आत्मनेपदपक्षे ईरिष्यते ईरिष्येते ईरिष्यन्ते ईरिष्यसे ईरिष्येथे ईरिष्यध्वे ईरिष्ये ईरिष्यावहे ईरिष्यामहे। ततः लोटि परस्मैपदपक्षे ईर्यतु ईर्यतात् ईर्यताम् ईर्यन्तु ईर्य ईर्यतात् ईर्यतम् ईर्यत ईर्याणि ईर्याव ईर्याम। आत्मनेपदपक्षे ईर्यताम् ईर्येताम् ईर्यन्ताम् ईर्यस्व ईर्येथाम् ईर्यध्वम् ईर्यै ईर्यावहै ईर्यामहि। लङि आडजादीनाम् आटश्च स्मर्तव्यम्। ततः परस्मैपदपक्षे ऐर्यत् ऐर्यताम् ऐर्यन् ऐर्यः ऐर्यतम् ऐर्यत ऐर्यम् ऐर्याव ऐर्यम्। आत्मनेपदपक्षे ऐर्यत ऐर्येताम् ऐर्यन्त ऐर्यथाः ऐर्येथाम् ऐर्यध्वम् ऐर्ये ऐर्यावहि ऐर्यामहि। ततः विधिलिङ्गि परस्मैपदपक्षे ईर्येत् ईर्येताम् ईर्येयुः ईर्येः ईर्येतम् ईर्येत ईर्येयम् ईर्येव ईर्येम। आत्मनेपदपक्षे ईर्येता ईर्येयाताम् ईर्येरन् ईर्येथाः ईर्येयाथाम् ईर्येध्वम् ईर्येय ईर्येवहि ईर्येमहि। ततः आशीलिङ्गि परस्मैपदपक्षे ईर्यात् ईर्यास्ताम् ईर्यासुः ईर्याः ईर्यास्तम् ईर्यास्त ईर्यासम् ईर्यास्व ईर्यास्म। आत्मनेपदपक्षे ईरीषीष्ट ईरीषीयास्ताम् ईरीषीरन् ईरीषीष्ठाः ईरीषीयास्थाम् ईरीषीध्वम् ईरीषीय ईरीषीवहि ईरीषीमहि। ततः लुङि परस्मैपदपक्षे ऐरीत् ऐरिष्टाम् ऐरिषुः ऐरीः ऐरिष्टम् ऐरिष्ट ऐरिषम् ऐरिष्व ऐरिष्म। आत्मनेपदपक्षे ऐरिष्ट ऐरिषाताम् ऐरिषत ऐरिष्ठाः ऐरिषाथाम् ऐरिध्वम् ऐरिषि ऐरिष्वहि ऐरिष्महि। ततः लृङि परस्मैपदपक्षे ऐरिष्यत् ऐरिष्यताम् ऐरिष्यन् ऐरिष्यः ऐरिष्यतम् ऐरिष्यत ऐरिष्यम् ऐरिष्याव ऐरिष्याम। आत्मनेपदपक्षे ऐरिष्यत ऐरिष्येताम् ऐरिष्यन्त ऐरिष्यथाः ऐरिष्येथाम् ऐरिष्यध्वम् ऐरिष्ये ऐरिष्यावहि ऐरिष्यामहि। ततः अग्रे कः धातुः इति पश्यामः। उषस्प्रभाती भावे एवं खलु। तत्र प्रभातकालः भवति खलु, अस्मिन् अर्थे उषस् इति धातुः। इदं प्रातिपदिकमपि अस्ति, प्रसिद्धमस्ति। क्षन्तव्यः अत्र कण्वादिभ्यो यक् इत्यनेन सूत्रेण तत्र यकि सति उषस्य इति धातुः अत्र सिद्धः भवति। सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञा भवति। समीचीनम्। प्रकृते तु एकविधानि एव रूपाणि भविष्यन्ति। लटि उषस्यति उषस्यतः उषस्यन्ति उषस्यसि उषस्यत्थः उषस्यथ उषस्यामि उषस्यावः उषस्यामः। लिटि
उषसाञ्चकार यस्य हलः इति स्मर्तव्यम् उषसाञ्चकार उषसाञ्चक्रतुः उषसाञ्चक्रुः उषसाञ्चकर्थ उषसाञ्चक्रतुः उषसाञ्चक्र उषसाञ्चकार उषसाञ्चकर उषसाञ्चकृव उषसाञ्चकृम भुविरिति उषसां बभूव उषसां बभूवतुः उषसां बभूवुः उषसां बभूविथ उषसां बभूवथुः उषसां बभूव उषसां बभूव उषसां बभूविव उषसां बभूविम असिरिति उषसामास उषसामासतुः उषसामासुः उषसामासिथ उषसामासथुः उषसामास उषसामास उषसामासिव उषसामासिम लुटि उषसिता उषसितारो उषसितारः उषसितासि उषसितास्थः उषसितास्थ उषसितास्मि उषसितास्वः उषसितास्मः लृटि लुटि उक्तानि लृटि उषसिष्यति उषसिष्यति उषसिष्यतः उषसिष्यन्ति उषसिष्यसि उषसिष्यथः उषसिष्यथ उषसिष्यामि उषसिष्यावः उषसिष्यामः लोटि उषस्यतु उषस्यतात् उषस्यताम् उषस्यन्तु उषस्य उषस्यतात् उषस्यतम् उषस्यत उषस्यानि उषस्याव उषस्याम लङि आडुजादिनामाटश्च औषस्यत् औषस्यताम् औषस्यन् औषस्यः औषस्यतम् औषस्यत औषस्यम् औषस्याव औषस्याम विधिनि उषस्येत् उषस्येताम् उषस्येयुः उषस्येह उषस्येतम् उषस्येत उषस्येयम् उषस्येव उषस्येम आशीलिङि उषस्यात् उषस्यास्ताम् उषस्यासुः उषस्याः उषस्यास्तम् उषस्यास्त उषस्यासम् उषस्यास्व उषस्यास्म लुङि औषसीत् औषसिष्टाम् औषसिषुः औषसीः औषसिष्टम् औषसिष्ट औषसिषम् औषसिष्व औषसिष्म लृङि औषसिष्यत् औषसिष्यताम् औषसिष्यन् औषसिष्यः औषसिष्यतम् औषसिष्यत औषसिष्यम् औषसिष्याव औषसिष्याम समीचीनम् अग्रे कथयति वेदधौर्त्ये स्वप्ने च अयं धातु धौर्त्यार्थे अपि भवति स्वप्नार्थे अपि भवति वेदधातोः तदेव कण्ड्वादिभ्यो यक् इत्यनेन यकि सति वेद्या इति भवति धातुः अस्य रूपाणि वदामः लटि वेद्यति वेद्यतः वेद्यन्ति वेद्यसि वेद्यथः वेद्यथ वेद्यामि वेद्यावः वेद्यामः लिटि वेदाञ्चकार वेदाञ्चक्रतुः वेदाञ्चक्रुः वेदाञ्चकर्थ वेदाञ्चक्रतुः वेदाञ्चक्र वेदाञ्चकार वेदाञ्चक्र वेदाञ्चक्रुः वेदाञ्चक्रिम भुविलिटि वेदाम्बभूव वेदाम्बभूवतुः वेदाम्बभूवुः वेदाम्बभूविध वेदाम्बभूवथुः वेदाम्बभूव वेदाम्बभूव वेदाम्बभूविव वेदाम्बभूविम असिलिटि वेदामास वेदामासतुः वेदामासुः वेदामासिथ वेदामासथुः वेदामास वेदामास वेदामासिव वेदामासिम लुटि वेदिता वेदितारौ वेदितारः वेदितासि वेदितास्थः वेदितास्थ वेदितास्मि वेदितास्वः वेदितास्मः लृटि वेदिष्यति वेदिष्यतः वेदिष्यन्ति वेदिष्यसि वेदिष्यथः वेदिष्यथ वेदिष्यामि वेदिष्यावः वेदिष्यामः लोटि वेद्यत वेद्यतात् वेद्यतां वेद्यन्तु वेद्यवेद्यतात् वेद्यतं वेद्यत वेद्यानि वेद्याव वेद्याम लङि अवेद्यत् अवेद्यताम् अवेद्यन् अवेद्यः अवेद्यतम् अवेद्यत अवेद्यम् अवेद्याव अवेद्याम विधिलिङि वेद्येत् वेद्येतां वेद्येयुः वेद्येः वेद्येतं वेद्येत वेद्येयं वेद्येव वेद्येम आशिलिङि वेद्यात् वेद्यास्तां वेद्यासुः वेद्याः वेद्यास्तं वेद्यास्त वेद्यासं वेद्यास्व वेद्यास्म लुङि अवेदीत् अवेदिष्टाम् अवेदिषुः अवेदीः अवेदिष्टम् अवेदिष्ट अवेदिषम् अवेदिष्व अवेदिष्म लृङि अवेदिष्यत् अवेदिष्यताम् अवेदिष्यन् अवेदिष्यः अवेदिष्यतम् अवेदिष्यत अवेदिष्यम् अवेदिष्याव अवेदिष्याम इमानि अत्र रूपाणि भवन्ति अग्रे कथयति मेधा आशुग्रहणे मेधायति इति व्याख्याता कथयति अत्र मेधः आशुग्रहणे आशुग्रहणं त्वरया बोधः सुग्रहणे इति पाठान्तरं नाम आशुग्रहणे इत्यस्य स्थाने सुग्रहणे नाम सरलतया ग्रहणे अथवा शोभनरीत्या ग्रहणे अपि भवति तत्र कण्ड्वादिभ्यो यक् इत्यनेन यकि सति तत्र मेधाय इति धातुः भवति अस्य लटि मेधायति मेधायतः मेधायन्ति मेधायसि मेधायथः मेधायथ मेधायामि मेधायावः मेधायामः अत्र हलः परतः यक् न भवति इति कृत्वा तस्य लोपः न भवति अतः लिटि मेधायाञ्चकार मेधायाञ्चक्रतुः मेधायाञ्चक्रुः मेधायाञ्चकृथ मेधायाञ्चक्रतुः मेधायाञ्चक्र मेधायाञ्चकार मेधायाञ्चक्र मेधायाञ्चकृव मेधायाञ्चक्रिम भुविलिटि मेधायां बभूव मेधायां बभूवतुः मेधायां बभूवुः मेधायां बभूविध मेधायां बभूवथुः मेधायां बभूव
मेधायां बभूव मेधायां बभूविव मेधायां बभूविम असिलिटि मेधायामास मेधायामासतुः मेधायामासुः मेधायामासिथ मेधायामासथुः मेधायामास मेधायामास मेधायामासिव मेधायामासिम लुटि मेधयिता मेधयितारो मेधयितारः मेधयितासि मेधयितास्थः मेधयितास्थ मेधयितास्मि मेधयितास्वः मेधयितास्मः लृटि मेधायिष्यति मेधायिष्यतः मेधायिष्यन्ति मेधायिष्यसि मेधायिष्यथः मेधायिष्यथ मेधायिष्यामि मेधायिष्यावः मेधायिष्यामः लोटि मेधायतु मेधायतात् मेधायतां मेधायन्तु मेधाया मेधायतं मेधायतात् मेधायतं मेधायत मेधायानि मेधायाव मेधायाम लङि अमेधायत अमेधायताम् अमेधायन् अमेधायः अमेधायतम् अमेधायत अमेधायम् अमेधायाव अमेधायाम विधिलिङि मेधायेत् मेधायेतां मेधायेयुः मेधायेः मेधायेतं मेधायेत मेधायेयं मेधायेव मेधायेम आशीलिङि मेधाय्यात् मेधाय्यास्तां मेधाय्यासुः मेधाय्याः मेधाय्यास्तं मेधाय्यास्त मेधाय्यास्त मेधाय्यासं मेधाय्यास्व मेधाय्यास्म लुङि अमेधायीत् अमेधायिष्टाम् अमेधायिषुः अमेधायीः अमेधायिष्टम् अमेधायिष्ट अमेधायिषम् अमेधायिष्व अमेधायिष्म लृङि अमेधायिष्यत अमेधायिष्यत् अमेधायिष्यताम् अमेधायिष्यन् अमेधायिष्यः अमेधायिष्यतम् अमेधायिष्यत अमेधायिष्यम् अमेधायिष्याव अमेधायिष्याम इति इमानि रूपाणि अत्र भवन्ति। अग्रे कथयति कुशुभक्षेपे कुशुभ्यति इति अदित् धातुः अयं तदेव कण्वादिभ्यो यकि सति कुशुभ्य इति धातुः जायते। ततः लटि कस्मिन् अर्थे क्षेपे क्षेपः नाम निन्दा कुशुभ्यति कुशुभ्यतः कुशुभ्यन्ति कुशुभ्यसि कुशुभ्यत्थः कुशुभ्यतः कुशुभ्यामि कुशुभ्यावः कुशुभ्याम ततः लिटि तत्रापि क्रीलिटि कुशुभञ्चकार अत्र यस्य हलः इत्यस्य प्रवृत्तिः भविष्यति आर्धधातुके परतः कुशुभञ्चकार कुशुभञ्चक्रतुः कुशुभञ्चक्रुः कुशुभञ्चकर्तः कुशुभञ्चक्रतुः कुशुभञ्चक्र कुशुभञ्चकार कुशुभञ्चकर कुशुभञ्चक्रिव कुशुभञ्चक्रिम ततः भूलिटि कुशुभहं बभूव कुशुभहं बभूवतुः कुशुभहं बभूवुः कुशुभहं बभूविथ कुशुभहं बभूवथुः कुशुभहं बभूव कुशुभहं बभूव कुशुभहं बभूविव कुशुभहं बभूविम असिलिटि कुशुभहमास कुशुभहमासतुः कुशुभहमासुः कुशुभहमासिथ कुशुभहमासथुः कुशुभहमास कुशुभहमास कुशुभहमासिव कुशुभहमासिम लुटि कुशुभिता कुशुभितारो कुशुभितारः कुशुभितासि कुशुभितास्थः कुशुभितास्थ कुशुभितास्मि कुशुभितास्वः कुशुभितास्मः लृटि कुशुभिष्यति कुशुभिष्यतः कुशुभिष्यन्ति कुशुभिष्यसि कुशुभिष्यथः कुशुभिष्यथ कुशुभिष्यामि कुशुभिष्यावः कुशुभिष्याम लृटि कुशुभ्यतु क्षन्तव्य लोटि कुशुभ्यतु कुशुभ्यतात् कुशुभ्यतां कुशुभ्यन्तु कुशुभ्य कुशुभ्यतात् कुशुभ्यतं कुशुभ्यत कुशुभ्यं कुशुभ्याणि कुशुभ्याणि एवं णत्वं भविष्यति कुशुभ्याणि कुशुभ्याव कुशुभ्याम लङि अकुशुभ्यत् अकुशुभ्यताम् अकुशुभ्यन् अकुशुभ्यः अकुशुभ्यतम् अकुशुभ्यत अकुशुभ्यम् अकुशुभ्याव अकुशुभ्याम विलङि कुशुभ्येत् कुशुभ्येतां कुशुभ्येयुः कुशुभ्येः कुशुभ्येतं कुशुभ्येत कुशुभ्येयं कुशुभ्येव कुशुभ्येम आशीलिः कुशुभ्यात् कुशुभ्यास्तां कुशुभ्यासुः कुशुभ्याः कुशुभ्यास्तं कुशुभ्यास्त कुशुभ्यासं कुशुभ्यास्व कुशुभ्यास्म लुङि अकुशुभीत् अकुशुभिष्टाम् अकुशुभिषुः अकुशुभीः अकुशुभिष्टम् अकुशुभिष्ट अकुशुभिषम् अकुशुभिष्व अकुशुभिष्म लृङि अकुशुभिष्यत् अकुशुभिष्यताम् अकुशुभिष्यन् अकुशुभिष्यः अकुशुभिष्यतम् अकुशुभिष्यत अकुशुभिष्यम् अकुशुभिष्याव अकुशुभिष्याम समीचीनम् अग्रे वर्तते मगधपरिवेष्टने नीचदास्ये इत्यन्ये सम्यक् रूपाणि वदामः मगध्य इति धातुः अत्र यगन्तः सम्पद्यते कण्वादिभ्यो यकित्यनेन यकिसति रूपाणि वदामः लटि मगध्यति मगध्यतः मगध्यन्ति मगध्यसि मगध्यत्थः मगध्यथ मगध्यामि मगध्यावः मगध्यामः लिटि यस्य हलः इति स्मर्तव्यं मगधञ्चकार मगधञ्चक्रतुः मगधञ्चक्रुः मगधञ्चकर्थः मगधञ्चक्रतुः मगधञ्चक्र मगधञ्चकार मगधञ्चकर मगधञ्चकृव मगधञ्चक्रिम भूरिटि
मगधां बभूव मगधां बभूवतुः मगधां बभूवुः मगधां बभूविथ मगधां बभूवतुः मगधां बभूव मगधां बभूव मगधां बभूविव मगधां बभूविम असिलिटि मगधामास मगधामासतुः मगधामासुः मगधामासिथ मगधामासतुः मगधामास मगधामास मगधामासिव मगधामासिम लुटि मगधिता मगधितारो मगधितारः मगधितासि मगधितास्तः मगधितास्थ मगधितास्मि मगधितास्वः मगधितास्मः लृटि मगधिष्यति मगधिष्यतः मगधिष्यन्ति मगधिष्यसि मगधिष्यत्थः मगधिष्यथः मगधिष्यामि मगधिष्यावः मगधिष्यामः लोटि मगध्यतु मगध्यतात् मगध्यतां मगध्यन्तु मगध्यमगध्यतात् मगध्यतं मगध्यत मगध्यं मगध्यानि मगध्याव मगध्यामः लङि अमगध्यत् अमगध्यताम् अमगध्यन् अमगध्यः अमगध्यतम् अमगध्यत अमगध्यम् अमगध्याव अमगध्यामः विधिलिङि मगध्येत् मगध्येतां मगध्येयुः मगध्येः मगध्येतं मगध्येत मगध्येयं मगध्येव मगध्येम आशिलिङि मगध्यात् मगध्यास्तां मगध्यासुः मगध्याः मगध्यास्तं मगध्यास्त मगध्यासं मगध्यास्व मगध्यास्म ततः लुङि अमगधीत् अमगधिष्ठाम् अमगधिषुः अमगधीः अमगधिष्ठम् अमगधिष्ठ अमगधिषम् अमगधिष्व अमगधिष्म लृङि अमगधिष्यत् अमगधिष्यताम् अमगधिष्यन् अमगधिष्यः अमगधिष्यतम् अमगधिष्यत अमगधिष्यम् अमगधिष्याव अमगधिष्याम इमानि रूपाणि भवन्ति अग्रे कथयति तन्तस् पम्पस् दुःखे तर्हि अस्मात् तदेव कण्वादिभ्यो यक् इति यकि सति तत्र तन्तस्य पम्पस्य इति रूपाणि भवन्ति रूपाणि वदामः लटि तन्तस्यति तन्तस्यतः तन्तस्यन्ति तन्तस्यसि तन्तस्यर्थः तन्तस्यथ तन्तस्यामि तन्तस्यावः तन्तस्यामः लिटि यस्य हलः इति स्मर्तव्यं तन्तसाञ्चकार तन्तसाञ्चक्रतुः तन्तसाञ्चक्रुः तन्तसाञ्चकर्थ तन्तसाञ्चक्रतुः तन्तसाञ्चक्र तन्तसाञ्चकार तन्तसाञ्चक्र तन्तसाञ्चकृव तन्तसाञ्चक्रिम भूरिटि तन्तसां बभूव तन्तसां बभूवतुः तन्तसां बभूवुः तन्तसां बभूविथ तन्तसां बभूवथुः तन्तसां बभूव तन्तसां बभूव तन्तसां बभूविव तन्तसां बभूविम असिलिटि तन्तसामास तन्तसामासतुः तन्तसामासुः तन्तसामासिथ तन्तसामासतुः तन्तसामास तन्तसामास तन्तसामासिव तन्तसामासिम लुटि तन्तसिता तन्तसितारो तन्तसितारः तन्तसितासि तन्तसितास्थः तन्तसितास्थ तन्तसितास्मि तन्तसितास्वः तन्तसितास्मः लृटि तन्तसिष्यति तन्तसिष्यतः तन्तसिष्यन्ति तन्तसिष्यसि तन्तसिष्यथः तन्तसिष्यन्ति तन्तसिष्यथा तन्तसिष्यामि तन्तसिष्यावः तन्तसिष्यामः लोटि तन्तस्यतु तन्तस्यतात् तन्तस्यतं तन्तस्यतां तन्तस्यन्तु तन्तस्य तन्तस्यतात् तन्तस्यतं तन्तस्यता तन्तस्यानि तन्तस्याव तन्तस्याम लङि अतन्तस्यत् अतन्तस्यताम् अतन्तस्यन् अतन्तस्यः अतन्तस्यतम् अतन्तस्यत अतन्तस्यम् अतन्तस्याव अतन्तस्याम विधिलिङि तन्तस्येत् तन्तस्येतां तन्तस्येयुः तन्तस्येह तन्तस्येतं तन्तस्येत तन्तस्येयं तन्तस्येव तन्तस्येम ततः आशीर्लिङि तन्तस्या तन्तस्यास्तां तन्तस्यासुः तन्तस्याः तन्तस्यास्तं तन्तस्यास्त तन्तस्यासं तन्तस्यास्व तन्तस्यास्म नुङि अतन्तसीत अतन्तसिष्टाम् अतन्तसिषुः अतन्तसीः अतन्तसिष्टम् अतन्तसिष्ठ अतन्तसिषम् अतन्तसिष्व अतन्तसिष्म लृङि अतन्तसिष्यत् अतन्तसिष्यताम् अतन्तसिष्यन् अतन्तसिष्यः अतन्तसिष्यतम् अतन्तसिष्यत अतन्तसिष्यम् अतन्तसिष्याव अतन्तसिष्याम अधुना पम्पस्य इत्यस्य रूपाणि वदामः अर्थस्तु समानः उक्तः एव पम्पस्यति पम्पस्यतः पम्पस्यन्ति पम्पस्यसि पम्पस्यत्थः पम्पस्यथः पम्पस्यामि पम्पस्यावः पम्पस्यामः लिटि तत्रापि क्रीलिटि पम्पसाञ्चकार पम्पसाञ्चक्रतुः पम्पसाञ्चक्रुः पम्पसाञ्चकर्थ पम्पसाञ्चक्रतुः पम्पसाञ्चक्र पम्पसाञ्चकार पम्पसाञ्चक्र पम्पसाञ्चकृव पम्पसाञ्चकृम भूलिटि पम्पसां बभूव पम्पसां बभूवतुः पम्पसां बभूवुः पम्पसां बभूवित पम्पसां बभूवथुः पम्पसां बभूव पम्पसां बभूव पम्पसां बभूविव पम्पसां बभूविम असिलिटि पम्पसामास पम्पसामासतुः पम्पसामासुः पम्पसामासिथ पम्पसामासतुः पम्पसामास पम्पसामास पम्पसामासिव पम्पसामासिम लुटि पम्पसिता पम्पसितारो पम्पसितारः पम्पसितासि पम्पसितास्थः पम्पसितास्थ पम्पसितास्मि पम्पसितास्वः पम्पसितास्मः लृटि पम्पसिष्यति पम्पसिष्यतः पम्पसिष्यन्ति पम्पसिष्यसि पम्पसिष्यथः पम्पसिष्यथा पम्पसिष्यामि पम्पसिष्यावः पम्पसिष्यामः लोटि
पंपस्यतु पंपस्यतात् पंपस्यतां पंपस्यन्तु पंपस्य पंपस्यतात् पंपस्यतं पंपस्यत पंपस्यानि पंपस्याप पंपस्याम लङि अपंपस्यत् अपंपस्यताम् अपंपस्यन् अपंपस्यः अपंपस्यतम् अपंपस्यत अपंपस्यम् अपंपस्याव अपंपस्याम विधिः पंपस्येत् पंपस्येतां पंपस्येयुः पंपस्येः पंपस्येतं पंपस्येत पंपस्येयं पंपस्येव पंपस्येम आशीलिङ्गे पंपस्यात् पंपस्यास्तां पंपस्यासुः पंपस्याः पंपस्यास्तं पंपस्यास्त पंपस्यासं पंपस्यास्व पंपस्यास्म लुङि अपंपसीत् अपंपसिष्टाम् अपंपसिषुः अपंपसीः अपंपसिष्टम् अपंपसिष्ट अपंपसिषम् अपंपसिष्व अपंपसिष्म लृङि अपंपसिष्यत् अपंपसिष्यताम् अपंपसिष्यन् अपंपसिष्यः अपंपसिष्यतम् अपंपसिष्यत अपंपसिष्यम् अपंपसिष्याव अपंपसिष्याम इमानि रूपाणि भवन्ति। अग्रे उच्यते सुख दुःख तत्क्रियायां सुख्यति दुःख्यति व्याख्यातः सुख्यति यकि अतो लोपः प्रातिपदिकेभ्यः यकि तु आर्धधातुकत्वाभावात् तल्लोपो न स्यादिति बोध्यं चौरादिकयोस्तु सुखयति दुःखयति इत्युक्तम् इति भावः। समीचीनम्। अस्तु रूपाणि वदामः। आम् तत्र सुख्यति लटि रूपाणि वदामः। सुख्य इति धातोः आदौ सुख्यति सुख्यतः सुख्यन्ति सुख्यसि सुख्यत्थः सुख्यतः सुख्यामि सुख्यावः सुख्यामः। समीचीनं। ततः लिटि यस्य हलः इति स्मर्तव्यं। क्रीं लिटि सुखाञ्चकार सुखाञ्चक्रतुः सुखाञ्चक्रुः सुखाञ्चकर्थः सुखाञ्चक्रतुः सुखाञ्चक्र सुखाञ्चकार सुखाञ्चकर सुखाञ्चकृ सुखाञ्चकृम भुविलिटि सुखां बभूव सुखां बभूवतुः सुखां बभूवुः सुखां बभूविथ सुखां बभूवतुः सुखां बभूव सुखां बभूव सुखां बभूविव सुखां बभूविम असिलिटि सुखामासा सुखामासतुः सुखामासुः सुखामासिथ सुखामासथुः सुखामास सुखामास सुखामासिव सुखामासिम। ततः लुटि सुखिता सुखितारो सुखितारः सुखितासि सुखितास्थः सुखितास्ता सुखितास्मि सुखितास्वः सुखितास्मः। लृटि सुखिष्यति सुखिष्यतः सुखिष्यन्ति सुखिष्यसि सुखिष्यत्थः सुखिष्यथः सुखिष्यामि सुखिष्यावः सुखिष्यामः। लोटि सुख्यतु सुख्यतात् सुख्यतां सुख्यन्तु सुख्य सुख्यतात् सुख्यतं सुख्यत सुख्यानि सुख्याव सुख्याम लङि असुख्यत् असुख्यताम् असुख्यन् असुख्यः असुख्यतम् असुख्यत असुख्यम् असुख्याव असुख्याम विधिलिङि सुख्येत् सुख्येतां सुख्येयुः सुख्येः सुख्येतं सुख्येत सुख्येयं सुख्येव सुख्येम आशीलिङि सुख्यात् सुख्यास्तां सुख्यासुः सुख्याः सुख्यास्तं सुख्यास्त सुख्यासं सुख्यास्व सुख्यास्म लुङि असुखीत् असुखिष्टाम् असुखिषुः असुखीः असुखिष्टम् असुखिष्ट असुखिषम् असुखिष्व असुखिष्म लृङि असुखिष्यत् असुखिष्यताम् असुखिष्यन् असुखिष्यः असुखिष्यतम् असुखिष्यत असुखिष्यम् असुखिष्याव असुखिष्याम। समीचीनं। ततः दुःख्या इति धातोः यङन्तस्य धातोः रूपाणि वदामः। लटि दुःख्यति दुःख्यतः दुःख्यन्ति दुःख्यसि दुःख्यथः दुःख्यथ दुःख्यामि दुःख्यावः दुःख्यामः। ततः लिटि क्रीं लिटि दुःखाञ्चकार दुःखाञ्चक्रतुः दुःखाञ्चक्रुः दुःखाञ्चकर्थः दुःखाञ्चक्रतुः दुःखाञ्चक्र दुःखाञ्चकार दुःखाञ्चक्र दुःखाञ्चकृव दुःखाञ्चकृम भुविलिटि दुःखां बभूव दुःखां बभूवतुः दुःखां बभूवुः दुःखां बभूविथ दुःखां बभूवथुः दुःखां बभूव दुःखां बभूव दुःखां बभूविव दुःखां बभूविम असिलिटि दुःखामास दुःखामासतुः दुःखामासुः दुःखामासिथ दुःखामासथुः दुःखामास दुःखामास दुःखामासिव दुःखामासिम। ततः लुटि दुःखिता दुःखितारो दुःखितारः दुःखितासि दुःखितास्थः दुःखितास्थ दुःखितास्मि दुःखितास्वः दुःखितास्मः। लृटि दुःखिष्यति दुःखिष्यतः दुःखिष्यन्ति दुःखिष्यसि दुःखिष्यथः दुःखिष्यथः दुःखिष्यामि दुःखिष्यावः दुःखिष्यामः। लोटि दुःख्यतु दुःख्यतात् दुःख्यतां दुःख्यन्तु दुःख्य दुःख्यतात् दुःख्यतं दुःख्यत दुःख्यानि दुःख्याव दुःख्यामः दुःख्यानि दुःख्याव दुःख्याम। लङि अदुःख्यत् अदुःख्यताम् अदुःख्यन् अदुःख्यः अदुःख्यतम् अदुःख्यत अदुःख्यम् अदुःख्याव अदुःख्याम। ततः विधिलिङि दुःखेत् दुःखेतां दुःखेयुः दुःखेः दुःखेतं दुःखेत दुःखेयं दुःखेव दुःखेम। ततः
आशीलिंगी दुःख्यात् दुःख्यास्तां दुःख्यासुः दुःख्याः दुःख्यास्तं दुःख्यास्ता दुःख्यासं दुःख्यास्व दुःख्यास्म लुङि अदुःखीत् अदुःखिष्टाम् अदुःखिषुः अदुःखीः अदुःखिष्टम् अदुःखिष्टा अदुःखिषम् अदुःखिष्व अदुःखिष्म लृङि अदुःखिष्यत् अदुःखिष्यताम् अदुःखिष्यन् अदुःखिष्यः अदुःखिष्यतम् अदुःखिष्यत अदुःखिष्यम् अदुःखिष्याव अदुःखिष्याम इमानि रूपाणि भवन्ति। तत्र मूले उक्तं सुखं दुःखं च अनुभवति इत्यर्थः। अस्तु सपरपूजायाम् इत्यस्ति अग्रे। तत्र तदेव कण्वादिभ्यः यक् इति यकि सति सपर्य इति भवति। समीचीनम्। अस्तु अत्र रूपाणि वदामः। सपर्यति सपर्यतः सपर्यन्ति सपर्यसि सपर्यथः सपर्यथः सपर्ययामि सपर्ययावः सपर्ययामः लिटि यस्य हलः सपराञ्चकार सपराञ्चकृतुः सपराञ्चक्रुः सपराञ्चक्रथ सपराञ्चकृथुः सपराञ्चक्र सपराञ्चकार सपराञ्चकर सपराञ्चकृव सपराञ्चकृम भुविलिटि सपरां बभूव सपरां बभूवतुः सपरां बभूवुः सपरां बभूविथ सपरां बभूवथुः सपरां बभूव सपरां बभूव सपरां बभूविव सपरां बभूविम असिलिटि सपरामास सपरामासतुः सपरामासुः सपरामासिथ सपरामासतुः सपरामास सपरामास सपरामासिव सपरामासिम लुटि सपरिता सपरितारौ सपरितारः सपरितासि सपरितास्थः सपरितास्था सपरितास्मि सपरितास्वः सपरितास्मः लुटि सपरिष्यति सपरिष्यतः सपरिष्यन्ति सपरिष्यसि सपरिष्यथः सपरिष्यथः सपरिष्यामि सपरिष्यावः सपरिष्यामः लोटि सपर्यतु सपर्यतात् सपर्यतां सपर्यन्तु सपर्यतात् सपर्यतं सपर्यत सपर्याणि सपर्याव सपर्यामलङि असपर्यत् असपर्यताम् असपर्यन् असपर्यः असपर्यतम् असपर्यता असपर्यम् असपर्याव असपर्याम विध्नि सपर्येत् सपर्येतां सपर्येयुः सपर्येः सपर्येतं सपर्येत सपर्येयं सपर्येव सपर्येम आशिलिङि सपर्यात् सपर्यास्तां सपर्यासुः सपर्याः सपर्यास्तं सपर्यास्ता सपर्यासं सपर्यास्व सपर्यास्म लुङि असपरीत् असपरिष्टाम् असपरिषुः असपरीः असपरिष्टम् असपरिष्टा असपरिषम् असपरिष्व असपरिष्म लृङि असपरिष्यत् असपरिष्यताम् असपरिष्यन् असपरिष्यः असपरिष्यतम् असपरिष्यत असपरिष्यम् असपरिष्याव असपरिष्याम इमानि रूपाणि अत्र भवन्ति। अग्रे आराकर्मणि इति उच्यते। तत्र मूले व्याख्याता कथयति आराकर्मणि कथ्यते आरा प्रतोदः तत्करणं कर्म आराकर्म। अधुना प्रतोदः इत्यस्य कोऽर्थः प्रतोदशब्दस्य अर्थः यदि ज्ञातः स्यात् तदा आराकर्म इत्येतस्यापि अर्थः ज्ञातः भवेत्। तदर्थं कोशः एकवारं द्रष्टव्यः। प्रतोदः अश्वादिताडनदण्डः प्राजनं प्रयवणं तोद्रं तोदनम् एतादृशाः अर्थाः तत्र दृश्यन्ते। विदारणम् इत्यपि क्वचित् अर्थाः दृश्यन्ते। व्याख्यात्र तावदेव उक्तम्। अस्तु रूपाणि वदामः। अरर य अरर्य इति जायते कण्वादिभ्यो यकिति यगन्तः धातुः। लटि अरर्यति अरर्यतः अरर्यन्ति अरर्यसि अरर्यथः अरर्यथ अरर्यामि अरर्यावः अरर्यामः लिटि क्रीडिटि अरराञ्चकार अरराञ्चकृतुः अरराञ्चक्रुः अरराञ्चकरथ अरराञ्चकृतुः अरराञ्चक्र अरराञ्चक्र अरराञ्चकार अरराञ्चक्र अरराञ्चकृव अरराञ्चकृम भुविलिटि अररां बभूव अररां बभूवतुः अररां बभूवुः अररां बभूविथ अररां बभूवथुः अररां बभूव अररां बभूव अररां बभूविव अररां बभूविम असिलिटि अररामास अररामासतुः अररामासुः अररामासिथ अररामासथुः अररामास अररामास अररामासिव अररामासिम लुटि अररिता अररितारौ अररितारः अररितासि अररितास्थः अररितास्थ अररितास्मि अररितास्वः अररितास्मः लृटि अररिष्यति अररिष्यतः अररिष्यन्ति अररिष्यसि अररिष्यथः अररिष्यथ अररिष्यामि अररिष्यावः अररिष्यामः लोटि अरर्यतु अरर्यतात् अरर्यताम् अरर्यन्तु अरर्य अरर्यतात् अरर्यतम् अरर्यत अरर्याणि अरर्याव अरर्याम लङि
आरर्यत् आरर्यताम् आरर्यन् आरर्यः आरर्यतम् आरर्यता आरर्यम् आरर्याव आरर्याम विधिलिङ्गे अरर्येत् अरर्येताम् अरर्येयुः अरर्येः अरर्येतम् अरर्येत अरर्येयम् अरर्येव अरर्येम आशीलिङ्गे अरर्यात् अरर्यास्ताम् अरर्यासुः अरर्याः अरर्यास्तम् अरर्यास्ता अरर्यासम् अरर्यास्व अरर्यास्म लङि आररीत् आररिष्टाम् आररिषुः आररीः आररिष्टम् आररिष्ट आररिषम् आररिष्व आररिष्म लृङि आररिष्यत् आररिष्यताम् आररिष्यन् आररिष्यः आररिष्यतम् आररिष्यत आररिष्यम् आररिष्याव आररिष्याम अग्रे कथयति भिषज् चिकित्सायाम् इति व्याख्याता कथयति भिषज्चिकित्सां जान्तोऽयं भिषज्यति इति नाम जकारान्तः एषः भवति धातुः इति रूपाणि वदामः ततः भिषज्य इति अत्र धातुः सम्पद्यते खलु अतः लटि भिषज्यति भिषज्यतः भिषज्यन्ति भिषज्यसि भिषज्यत्थः भिषज्यथः भिषज्यामि भिषज्यावः भिषज्यामः लिटि यस्य हलः इति स्मर्तव्यं भिषजाञ्चकार भिषजाञ्चक्रतुः भिषजाञ्चक्रुः भिषजाञ्चकर्थ भिषजाञ्चक्रतुः भिषजाञ्चक्र भिषजाञ्चकार भिषजाञ्चक्र भिषजाञ्चकृ भिषजाञ्चकृम एवं खलु ततः भूलिटि भिषजां बभूव भिषजां बभूवतुः भिषजां बभूवुः भिषजां बभूविधः भिषजां बभूवतुः भिषजां बभूव भिषजां बभूव भिषजां बभूविव भिषजां बभूविम असिलिटि भिषजामास भिषजामासतुः भिषजामासुः भिषजामासिथ भिषजामासथुः भिषजामास भिषजामास भिषजामासिव भिषजामासिम लुटि भिषजिता भिषजितारो भिषजितारः भिषजितासि भिषजितास्थः भिषजितास्थः भिषजितास्मि भिषजितास्वः भिषजितास्मः लुटि भिषजिष्यति भिषजिष्यतः भिषजिष्यन्ति भिषजिष्यसि भिषजिष्यत्थः भिषजिष्यथः भिषजिष्यामि भिषजिष्यावः भिषजिष्यामः लोटि भिषज्यतु भिषज्यतात भिषज्यतां भिषज्यन्तु भिषज्य भिषज्यतात भिषज्यतं भिषज्यत भिषज्यानि भिषज्याव भिषज्याम लङि अभिषज्यत् अभिषज्यताम् अभिषज्यन् अभिषज्यः अभिषज्यतम् अभिषज्यत अभिषज्यम् अभिषज्याव अभिषज्याम विधिलिङि भिषज्येत् भिषज्येतां भिषज्येयुः भिषज्येः भिषज्येतं भिषज्येत भिषज्येयं भिषज्येव भिषज्येम आशिलिङि भिषज्यात् भिषज्यास्तां भिषज्यासुः भिषज्याः भिषज्यास्तं भिषज्यास्त भिषज्यासं भिषज्यास्व भिषज्यास्म लुङि अभिषजीत् अभिषजिष्टाम् अभिषजिषुः अभिषजीः अभिषजिष्टम् अभिषजिष्ट अभिषजिषम् अभिषजिष्व अभिषजिष्म लृङि अभिषजिष्यत् अभिषजिष्यताम् अभिषजिष्यन् अभिषजिष्यः अभिषजिष्यतम् अभिषजिष्यत अभिषजिष्यम् अभिषजिष्याव अभिषजिष्याम इति इमानि अत्र रूपाणि भवन्ति अग्रे भिषणज् उपसेवायां सम्यक् अस्य भिषणज्य इति धातुः यगन्तः कण्वादिभ्यो यक् इति यगन्तः भिषणज्य इति धातुः सिद्धः भवति अस्य रूपाणि वदामः लटि भिषणज् इति अस्ति खलु एवं तर्हि भिषणज्य एवं भिषणज्यति भिषणज्यतः भिषणज्यन्ति भिषणज्यसि भिषणज्यथः भिषणज्यथः भिषणज्यामि भिषणज्यावः भिषणज्यामः लिटि क्रीलिटि भिषणजाञ्चकार भिषणजाञ्चक्रतुः भिषणजाञ्चक्रुः भिषणजाञ्चकर्थ भिषणजाञ्चक्रतुः भिषणजाञ्चक्र भिषणजाञ्चकार भिषणजाञ्चक्र भिषणजाञ्चकृव भिषणजाञ्चकृम भूरिटि भिषणजां बभूव भिषणजां बभूवतुः भिषणजां बभूवुः भिषणजां बभूविथ भिषणजां बभूवथुः भिषणजां बभूव भिषणजां बभूव भिषणजां बभूविव भिषणजां बभूविम असिलिटि भिषणजामास भिषणजामासतुः भिषणजामासुः भिषणजामासिथ भिषणजामासथुः भिषणजामास भिषणजामास भिषणजामासिव भिषणजामासिम लुटि भिषणजिता भिषणजितारो भिषणजितारः भिषणजितासि भिषणजितास्थः भिषणजितास्थ भिषणजितास्मि भिषणजितास्वः भिषणजितास्मः ततः लृटि भिषणजिष्यति भिषणजिष्यतः भिषणजिष्यन्ति भिषणजिष्यसि भिषणजिष्यत्थः भिषणजिष्यथा भिषणजिष्यामि भिषणजिष्यावः भिषणजिष्यामः लोटि भिषणज्यतु भिषणज्यतात् भिषणज्यतां भिषणज्यन्तु भिषणज्य भिषणज्यतात् भिषणज्यतं भिषणज्यत भिषणज्यानि भिषणज्याव भिषणज्याम लुङि क्षन्तव्यं लङि अभिषणज्यत् अभिषणज्यताम् अभिषणज्यन् अभिषणज्यः अभिषणज्यतम् अभिषणज्यत अभिषणज्यम् अभिषणज्याव अभिषणज्याम ततः विधिलिङि भिषणज्येत् भिषणज्येतां भिषणज्येयुः भिषणज्येः भिषणज्येतं भिषणज्येत भिषणज्येयं भिषणज्येव भिषणज्येम आशीलिङि भिषणज्यात् भिषणज्यास्तां भिषणज्यासुः भिषणज्याः भिषणज्यास्तं भिषणज्यास्त भिषणज्यासं भिषणज्यास्व भिषणज्यास्म लुङि
अभिष्णजीत् अभिष्णजिष्टाम् अभिष्णजिषुः अभिष्णजीः अभिष्णजिष्टम् अभिष्णजिष्ट अभिष्णजिषम् अभिष्णजिष्व अभिष्णजिष्म। ततः अग्रे भवति धातु इषुधशरधारणे इति। शरधारणार्थे अयं धातुः भवति। रूपाणि कथयामः। तत्र कण्डवादिभ्यः यक्यते यगन्तः इषुध्य इति धातुः सिद्ध्यति अकारलोपे सति। तत्र लिटि अक्षन्तः लटि इषुध्यति इषुध्यतः इषुध्यन्ति इषुध्यसि इषुध्यतः इषुध्यतः इषुध्यामि इषुध्यावः इषुध्यामः। लिटि इषुदहञ्चकार इषुदहञ्चक्रतुः इषुदहञ्चक्रुः इषुदहञ्चकर्थ इषुदहञ्चक्रतुः इषुदहञ्चक्र इषुदहञ्चकार इषुदहञ्चक्र इषुदहञ्चक्रिव इषुदहञ्चक्रिम। भुवि लिटि इषुदहं बभूव इषुदहं बभूवतुः इषुदहं बभूवुः इषुदहं बभूविथ इषुदहं बभूवथुः इषुदहं बभूव इषुदहं बभूव इषुदहं बभूविव इषुदहं बभूविम। असिलिटि इषुदः मास इषुदः मासतुः इषुदः मासुः इषुदः मासिथ इषुदः मासथुः इषुदः मास इषुदः मास इषुदः मासिव इषुदः मासिम। लुटि इषुधिता इषुधितारो इषुधितारः इषुधितासि इषुधितास्थः इषुधितास्थ इषुधितास्मि इषुधितास्वः इषुधितास्मः। लृटि इषुधिष्यति इषुधिष्यतः इषुधिष्यन्ति इषुधिष्यसि इषुधिष्यथः इषुधिष्यथः इषुधिष्यामि इषुधिष्यावः इषुधिष्यामः। लोटि इषुध्यतु इषुध्यतात् इषुध्यताम् इषुध्यन्तु इषुध्य इषुध्यतात् इषुध्यतम् इषुध्यत इषुध्यानि इषुध्याव इषुध्याम। लङि ऐषुध्यत् ऐषुध्यताम् ऐषुध्यन् ऐषुध्यः ऐषुध्यतम् ऐषुध्यत ऐषुध्यम् ऐषुध्याव ऐषुध्याम। विधिनि इषुध्येत् इषुध्येताम् इषुध्येयुः इषुध्येः इषुध्येत इषुध्येत नैव इषुध्येः इषुध्येतम् इषुध्येत इषुध्येयम् इषुध्येव इषुध्येम। आशीलिङ्गि इषुध्यात् इषुध्यास्ताम् इषुध्यासुः इषुध्याः इषुध्यास्तम् इषुध्यास्त इषुध्यासम् इषुध्यास्व इषुध्यास्म। नुङि ऐषुधीत् ऐषुधिष्टाम् ऐषुधिषुः ऐषुधीः ऐषुधिष्टम् ऐषुधिष्ट ऐषुधिषम् ऐषुधिष्व ऐषुधिष्म। लृङि ऐषुधिष्यत् ऐषुधिष्यताम् ऐषुधिष्यन् ऐषुधिष्यः ऐषुधिष्यतम् ऐषुधिष्यत ऐषुधिष्यम् ऐषुधिष्याव ऐषुधिष्याम। इति इमानि रूपाणि भवन्ति। अग्रे चरणवरणगतौ गत्यर्थकौ एतौ धातौ स्तः। चरणशब्दात् यकि खण्डवादिभ्यो यक् चरण्य वर्णशब्दात् वरण्य एवं धातुद्वयं भवति। चरण्य इत्येतस्य आदौ रूपाणि वदामः। चरण्यति चरण्यतः चरण्यन्ति चरण्यसि चरण्यथः चरण्यथ चरण्यामि चरण्यावः चरण्यामः। ततः लिटि क्रीण्डिटि चरणाञ्चकार चरणाञ्चक्रतुः चरणाञ्चक्रुः चरणाञ्चकर्थ चरणाञ्चक्रतुः चरणाञ्चक्र चरणाञ्चकार चरणाञ्चक्र चरणाञ्चक्रुः चरणाञ्चक्रिम। भूलिटि चरणां बभूव चरणां बभूवतुः चरणां बभूवुः चरणां बभूविथ चरणां बभूवथुः चरणां बभूव चरणां बभूव चरणां बभूविव चरणां बभूविम। असिलिटि चरणामास चरणामासतुः चरणामासुः चरणामासिथ चरणामासथुः चरणामास चरणामास चरणामासिव चरणामासिम। लुटि चरणिता चरणितारो चरणितारः चरणितासि चरणितास्थः चरणितास्थ चरणितास्मि चरणितास्व चरणितास्मः। लृटि चरणिष्यति चरणिष्यतः चरणिष्यन्ति चरणिष्यसि चरणिष्यथः चरणिष्यथः चरणिष्यामि चरणिष्यावः चरणिष्यामः। लोटि चरण्यतु चरण्यतात् चरण्यतां चरण्यन्तु चरण्य चरण्यतात् चरण्यतं चरण्यत चरण्यानि चरण्याव चरण्याम। लङि अचरण्यत् अचरण्यताम् अचरण्यन् अचरण्यः अचरण्यतम् अचरण्यत अचरण्यम् अचरण्याव अचरण्याम। विधिनि चरण्ये चरण्येतां चरण्येयुः चरण्येः चरण्येतं चरण्येत चरण्येयं चरण्येव चरण्येम। आशीलिङ्गि चरण्यात् चरण्यास्तां चरण्यासुः चरण्याः चरण्यास्तं चरण्यास्त चरण्यासं चरण्यास्व चरण्यास्म। लुङि अचरणीत् अचरणिष्टाम् अचरणिषुः अचरणीः अचरणिष्टम् अचरणिष्ट अचरणिष्यम् अचरणिष्व अचरणिष्म। ततः लृङि अचरणिष्यत् अचरणिष्यताम् अचरणिष्यन् अचरणिष्यः अचरणिष्यतम् अचरणिष्यत अचरणिष्यम् अचरणिष्याव अचरणिष्याम। ततः लिटि क्षन्तव्यः वरण्यति धातुः लटि वरण्यति वरण्यतः वरण्यन्ति वरण्यसि वरण्यथः वरण्यथ वरण्यामि वरण्यावः वरण्यामः। लिटि क्रीण्लिटि वर्णाञ्चकार वर्णाञ्चक्रतुः वर्णाञ्चक्रुः वर्णाञ्चकर्थः वर्णाञ्चक्रतुः वर्णाञ्चक्र वर्णाञ्चकार वर्णाञ्चकर वर्णाञ्चक्रिव वर्णाञ्चक्रिम। भूलिटि वर्णां बभूव वर्णां बभूवतुः वर्णां बभूवुः वर्णां बभूविथ वर्णां बभूवथुः वर्णां बभूव वर्णां बभूव वर्णां बभूविव वर्णां बभूविम। असिलिटि वर्णामास वर्णामासतुः वर्णामासुः वर्णामासिथ वर्णामासथुः वर्णामास वर्णामास वर्णामासिव वर्णामासिम। लुटि वर्णिता वर्णितारो वर्णितारः वर्णितासि वर्णितास्थः वर्णितास्थ वर्णितास्मि वर्णितास्वः वर्णितास्मः। लुटि
वर्णिता क्षन्तव्य लृटि वर्णिष्यति वर्णिष्यतः वर्णिष्यन्ति वर्णिष्यसि वर्णिष्यत्थः वर्णिष्यथः वर्णिष्यामि वर्णिष्यावः वर्णिष्यामः लोटि वर्ण्यतु वर्ण्यतात् वर्ण्यतां वर्ण्यन्तु वर्ण्यवर्ण्यतात् वर्ण्यतं वर्ण्यत वर्ण्यानि वर्ण्याव वर्ण्याम लङि अवर्ण्यत् अवर्ण्यताम् अवर्ण्यन् अवर्ण्यः अवर्ण्यतम् अवर्ण्यत अवर्ण्यम् अवर्ण्याव अवर्ण्याम ततः विधिलिङि वर्ण्येत् वर्ण्येतां वर्ण्येयुः वर्ण्येः वर्ण्येतं वर्ण्येत वर्ण्येयं वर्ण्येव वर्ण्येम आश्रिलिङि वर्ण्यात् वर्ण्यास्तां वर्ण्यासुः वर्ण्याः वर्ण्यास्तं वर्ण्यास्ता वर्ण्यासं वर्ण्यास्व वर्ण्यास्म लुङि अवर्णीत् अवर्णिष्टाम् अवर्णीषुः अवर्णीः अवर्णिष्टम् अवर्णिष्टा अवर्णिषम् अवर्णिष्व अवर्णिष्म लृङि अवर्णिष्यत् अवर्णिष्यताम् अवर्णिष्यन् अवर्णिष्यः अवर्णिष्यतम् अवर्णिष्यता अवर्णिष्यम् अवर्णिष्याव अवर्णिष्याम सम्यक् अग्रे वर्तते चूरणचौर्ये चौर्यार्थे वर्तते अत्रापि कण्वादिभ्यो यकिति यकि सति चूरण्या इति धातुः सम्पद्यते अस्य लटि चूरण्यति चूरण्यतः चूरण्यन्ति चूरण्यसि चूरण्यत्थः चूरण्यतः चूरण्यामि चूरण्यावः चूरण्यामः लिटि चूर्णाञ्चकार चूर्णाञ्चक्रतुः चूर्णाञ्चक्रुः चूर्णाञ्चकर्थ चूर्णाञ्चक्रतुः चूर्णाञ्चक्र चूर्णाञ्चकार चकर चूर्णाञ्चक्रिव चूर्णाञ्चक्रिम भूरिडि चूर्णां बभूव चूर्णां बभूवतुः चूर्णां बभूवुः चूर्णां बभूविथ चूर्णां बभूवथुः चूर्णां बभूव चूर्णां बभूव चूर्णां बभूविव चूर्णां बभूविम असिरिटि चूर्णामासा चूर्णामासतुः चूर्णामासुः चूर्णामासिथ चूर्णामासतुः चूर्णामासा चूर्णामासा चूर्णामासिव चूर्णामासिम लुटि चूर्णिता चूर्णितारौ चूर्णितारः चूर्णितासि चूर्णितास्थः चूर्णितास्था चूर्णितास्मि चूर्णितास्वः चूर्णितास्मः लुटि चूर्णिष्यति चूर्णिष्यतः चूर्णिष्यन्ति चूर्णिष्यसि चूर्णिष्यत्थः चूर्णिष्यथः चूर्णिष्यामि चूर्णिष्यावः चूर्णिष्यामः लोटि चूरण्यतु चूरण्यतात् चूरण्यतां चूरण्यन्तु चूरण्यतात् चूरण्यतं चूरण्यत चूरण्यानि चूरण्याव चूरण्याम लङि अचूरण्यत् अचूरण्यताम् अचूरण्यन् अचूरण्यः अचूरण्यतम् अचूरण्यत अचूरण्यम् अचूरण्याव अचूरण्याम विधिलिङि चूरण्येत् चूरण्येतां चूरण्येयुः चूरण्येः चूरण्येतं चूरण्येत चूरण्येयं चूरण्येव चूरण्येम आशीर्लिङ्गि चूरण्यात् चूरण्यास्तां चूरण्यासुः चूरण्याः चूरण्यास्तं चूरण्यास्ता चूरण्यासं चूरण्यास्व चूरण्यास्म लुङि अचूरणीत् अचूरणिष्टाम् अचूरणिषुः अचूरणीः अचूरणिष्टम् अचूरणिष्ट अचूरणिषम् अचूरणिष्व अचूरणिष्म लृङि अचूरणिष्यत् अचूरणिष्यताम् अचूरणिष्यन् अचूरणिष्यः अचूरणिष्यतम् अचूरणिष्यत अचूरणिष्यम् अचूरणिष्याव अचूरणिष्याम अग्रे वर्तते धातुः तूरणत्वरायाम् इति कथयति अत्रापि कण्वादिभ्यो यकि सति तूरण्य इति धातुः सिद्ध्यति अत्र लिटि क्षन्तव्य लटि तुरण्यति तुरण्यतः तुरण्यन्ति तुरण्यसि तुरण्यत्थः तुरण्यथ तुरण्यामि तुरण्यावः तुरण्यामः लिटि तूर्णाञ्चकार तूर्णाञ्चक्रतुः तूर्णाञ्चक्रुः तूर्णाञ्चकर्थ तूर्णाञ्चक्रतुः तूर्णाञ्चक्र तूर्णाञ्चकार तूर्णाञ्चकर तूर्णाञ्चक्रिव तूर्णाञ्चक्रिम भुविलिटि तूर्णां बभूव तूर्णां बभूवतुः तूर्णां बभूवुः तूर्णां बभूविध तूर्णां बभूवथुः तूर्णां बभूव तूर्णां बभूव तूर्णां बभूविव तूर्णां बभूविम असिलिटि तूर्णामासा तूर्णामासतुः तूर्णामासुः तूर्णामासिथ तूर्णामासथुः तूर्णामासा तूर्णामासा तूर्णामासिव तूर्णामासिम ततः लुटि तूरणिता तूरणितारौ तूरणितारः तूरणितासि तूरणितास्थः तूरणितास्था तूरणितास्मि तूरणितास्वः तूरणितास्मः लृटि तूरणिष्यति तूरणिष्यतः तूरणिष्यन्ति तूरणिष्यसि तूरणिष्यथः तूरणिष्यथ तूरणिष्यामि तूरणिष्यावः तूरणिष्यामः लोटि तुरण्यतु तुरण्यतात् तुरण्यतां तुरण्यन्तु तुरण्यतुरण्यतात् तुरण्यतं तुरण्यत तुरण्यानि तुरण्याव तुरण्याम लङि अतुरण्यत् अतुरण्यताम् अतुरण्यन् अतुरण्यः अतुरण्यतम् अतुरण्यत अतुरण्यम् अतुरण्याव अतुरण्याम विधिलिङि तुरण्येत् तुरण्येतां तुरण्येयुः तुरण्येः तुरण्येतं तुरण्येत तुरण्येयं तुरण्येव तुरण्येम आशीर्लिङि तुरण्यात् तुरण्यास्तां तुरण्यासुः तुरण्याः तुरण्यास्तं तुरण्यास्त तुरण्यासं तुरण्यास्व तुरण्यास्म लुङि
अतुरणीत अतुरणिष्टाम अतुरणिषुः अतुरणीः अतुरणिष्टम अतुरणिष्ट अतुरणिषम अतुरणिष्व अतुरणिष्म लृङि अतुरणिष्यत् अतुरणिष्यताम अतुरणिष्यन् अतुरणिष्यः अतुरणिष्यतम अतुरणिष्यत अतुरणिष्यम अतुरणिष्याव अतुरणिष्याम। ततः अग्रे धातुः भवति भुरणधारणपोषणयोः। धारणपोषणार्थे अयं धातुः वर्तते। अस्य कण्वादिभ्यो यकि सति भुरण्य इति धातुः जायते रूपाणि वदामः। लटि भुरण्यति भुरण्यतः भुरण्यन्ति भुरण्यसि भुरण्यत्थः भुरण्यथ भुरण्यामि भुरण्यावः भुरण्यामः। लिटि भुरणाञ्चकार भुरणाञ्चक्रतुः भुरणाञ्चक्रुः भुरणाञ्चकरथ भुरणाञ्चक्रतुः भुरणाञ्चक्र भुरणाञ्चकार भुरणाञ्चकर भुरणाञ्चकृव भुरणाञ्चकृम। ततः भूलिटि भुरणां बभूव भुरणां बभूवतुः भुरणां बभूवुः भुरणां बभूविथ भुरणां बभूवतुः भुरणां बभूव भुरणां बभूव भुरणां बभूविव भुरणां बभूविम। असिलिटि भुरणामास भुरणामासतुः भुरणामासुः भुरणामासिथ भुरणामासतुः भुरणामास भुरणामास भुरणामासिव भुरणामासिम। तथा लुटि क्षन्तव्य लुटि भुरणिता भुरणितारो भुरणितारः भुरणितासि भुरणितास्थः भुरणितास्थ भुरणितास्मि भुरणितास्वः भुरणितास्मः। लृटि भुरणिष्यति भुरणिष्यतः भुरणिष्यन्ति भुरणिष्यसि भुरणिष्यत्थः भुरणिष्यथ भुरणिष्यामि भुरणिष्यावः भुरणिष्यामः। लोटि भुरण्यतु भुरण्यतात् भुरण्यतां भुरण्यन्तु भुरण्य भुरण्यतात् भुरण्यतं भुरण्यत भुरण्यानि भुरण्याव भुरण्याम। लङि अभुरण्यत् अभुरण्यताम् अभुरण्यन् अभुरण्यः अभुरण्यतम् अभुरण्यत अभुरण्यम् अभुरण्याव अभुरण्याम। विधिलिङि भुरण्येत् भुरण्येतां भुरण्येयुः भुरण्येः भुरण्येतं भुरण्येत भुरण्येयं भुरण्येव भुरण्येम। आशिलिङि भुरण्यात् भुरण्यास्तां भुरण्यासुः भुरण्याः भुरण्यास्तं भुरण्यास्त भुरण्यासं भुरण्यास्व भुरण्यास्म। लुङि अभुरणीत् अभुरणिष्टाम् अभुरणिषुः अभुरणीः अभुरणिष्टम् अभुरणिष्ट अभुरणिषम् अभुरणिष्व अभुरणिष्म। लृङि अभुरणिष्यत् अभुरणिष्यताम् अभुरणिष्यन् अभुरणिष्यः अभुरणिष्यतम् अभुरणिष्यत अभुरणिष्यम् अभुरणिष्याव अभुरणिष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते गद्गदवाक्स्खलने इति कथयति। वाक्स्खलनार्थे अयं धातुः भवति खलु। अत्र कण्वादिभ्यो यकि सति गद्गद्य इति धातुः जायते। अस्य रूपाणि वदामः। तत्र लटि गद्गद्यति गद्गद्यतः गद्गद्यन्ति गद्गद्यसि गद्गद्यथः गद्गद्यथ गद्गद्यामि गद्गद्यावः गद्गद्यामः। ततः लिटि क्रीलिटि गद्गद्याञ्चकार गद्गद्याञ्चक्रतुः गद्गद्याञ्चक्रुः गद्गद्याञ्चकरथ गद्गद्याञ्चक्रतुः गद्गद्याञ्चक्र गद्गद्याञ्चकार गद्गद्याञ्चकर गद्गद्याञ्चकृव गद्गद्याञ्चकृम। भूलिटि गद्गदां बभू क्षन्तव्यः यस्य हलः इत्यस्य प्रवृत्तिः भविष्यति खलु। पुनः वदामि क्रीलिटि गद्गदाञ्चकार गद्गदाञ्चक्रतुः गद्गदाञ्चक्रुः गद्गदाञ्चकरथ गद्गदाञ्चक्रतुः गद्गदाञ्चक्र गद्गदाञ्चकार गद्गदाञ्चकार गद्गदाञ्चकर गद्गदाञ्चकृव गद्गदाञ्चक्रम। भूलिटि गद्गदां बभूव गद्गदां बभूवतुः गद्गदां बभूवुः गद्गदां बभूविथ गद्गदां बभूवतुः गद्गदां बभूव गद्गदां बभूव गद्गदां बभूविव गद्गदां बभूविम। असिलिटि गद्गदामास गद्गदामासतुः गद्गदामासुः गद्गदामासिथ गद्गदामासतुः गद्गदामास गद्गदामास गद्गदामासिव गद्गदामासिम। लुटि गद्गदिता गद्गदितारो गद्गदितारः गद्गदितासि गद्गदितास्थः गद्गदितास्थ गद्गदितास्मि गद्गदितास्वः गद्गदितास्मः। लृटि गद्गदिष्यति गद्गदिष्यतः गद्गदिष्यन्ति गद्गदिष्यसि गद्गदिष्यत्थः गद्गदिष्यथ गद्गदिष्यामि गद्गदिष्यावः गद्गदिष्यामः। लोटि गद्गद्यतु गद्गद्यतात् गद्गद्यतां गद्गद्यन्तु गद्गद्य गद्गद्यतात् गद्गद्यतं गद्गद्यत गद्गद्यानि गद्गद्याव गद्गद्याम। लङि अगद्गद्यत् अगद्गद्यत् अगद्गद्यताम् अगद्गद्यन् अगद्गद्यः अगद्गद्यतम् अगद्गद्यत अगद्गद्यम् अगद्गद्याव अगद्गद्याम। विधिलिङि गद्गद्येत् गद्गद्येतां गद्गद्येयुः गद्गद्येः गद्गद्येतं गद्गद्येत गद्गद्येयं गद्गद्येव गद्गद्येम। आशिलिङि गद्गद्यात् गद्गद्यास्तां गद्गद्यासुः गद्गद्याः गद्गद्यास्तं गद्गद्यास्ता गद्गद्यासं गद्गद्यास्व गद्गद्यास्म। लुङि अगद्गदीत् अगद्गदिष्टाम् अगद्गदिषुः अगद्गदीः अगद्गदिष्टम् अगद्गदिष्ट अगद्गदिशम् अगद्गदिष्व अगद्गदिष्म। लृङि अगद्गदिष्यत् अगद्गदिष्यताम् अगद्गदिष्यन् अगद्गदिष्यः अगद्गदिष्यतम् अगद्गदिष्यत अगद्गदिष्यम् अगद्गदिष्याव अगद्गदिष्याम।
इमानि रूपाणि भवन्ति। अग्रे धातुः अस्ति तत्र एला। एला केला खेला विलासे। इले इत्यन्ये केषाञ्चन मते इला इत्यपि भवति। अस्तु, एला इति यथा वर्तते धातु तथा वयम् अत्र एला केला खेला इति धातुत्रयं यद् विलासार्थे वर्तते तद् धातुत्रयस्य क्रमशः रूपाणि वदामः। तत्र आदौ एला इत्येतस्य रूपाणि वदामः। तत्र एला इत्यस्मात् कण्वादिभ्यो यकि सति एलाया इति धातुः जायते। रूपाणि वदामः। एलायति एलायतः एलायन्ति एलायसि एलायथः एलायथ एलायामि एलायावः एलायामः। लिटि क्रीलिटि। एलायाञ्चकार एलायाञ्चक्रतुः एलायाञ्चक्रुः एलायाञ्चकर्थ एलायाञ्चक्रतुः एलायाञ्चक्र एलायाञ्चकार एलायाञ्चक्र एलायाञ्चकृप एलायाञ्चकृम। भुविलिटि। एलायां बभूव एलायां बभूवतुः एलायां बभूवुः एलायां बभूविथ एलायां बभूवथुः एलायां बभूव एलायां बभूव एलायां बभूविव एलायां बभूविम। असिलिटि। एलायामास एलायामासतुः एलायामासुः एलायामासिथ एलायामासथुः एलायामास एलायामास एलायामासिव एलायामासिम। लुटि। एलायिता एलायितारौ एलायितारः एलायितासि एलायितास्थः एलायितास्थ एलायितास्मि एलायितास्वः एलायितास्मः। लृटि। एलायिष्यति एलायिष्यतः एलायिष्यन्ति एलायिष्यसि एलायिष्यथः एलायिष्यथ एलायिष्यामि एलायिष्यावः एलायिष्यामः। ततः लोटि। एलायतु एलायतात् एलायताम् एलायन्तु एलाय एलायतात् एलायतम् एलायत एलायानि एलायाव एलायम। लङि। आर्जादिनमाटश्च। ऐलायत् ऐलायताम् ऐलायन् ऐलायः ऐलायतम् ऐलायत ऐलायम् ऐलायाव ऐलायम। लङि। क्षन्तव्ये विधिलिङि। एलायेत् एलायेताम् एलायेयुः एलायेः एलायेतम् एलायेत एलायेयम् एलायेव एलायेम। आशीर्लिङि। एलाय्यात् एलाय्यास्ताम् एलाय्यासुः एलाय्याः एलाय्यास्तम् एलाय्यास्त एलाय्यासम् एलाय्यास्व एलाय्यास्म। लुङि। एलायीत् एलायिष्ठाम् एलायिषुः एलायीः एलायिष्टम् एलायिष्ट एलायिषम् एलायिष्व एलायिष्म। लृङि। ऐलायिष्यत् ऐलायिष्यताम् ऐलायिष्यन् ऐलायिष्यः ऐलायिष्यतम् ऐलायिष्यत ऐलायिष्यम् ऐलायिष्याव ऐलायिष्याम। ततः अग्रे केला इत्युक्तं खलु। अस्य रूपाणि वदामः। केलाय इति भवति धातुः। लटि। केलायति केलायतः केलायन्ति केलायसि केलायथः केलायथः केलायामि केलायावः केलायामः। क्रीलिटि। केलायाञ्चकार केलायाञ्चक्रतुः केलायाञ्चक्रुः केलायाञ्चकर्थ केलायाञ्चक्रतुः केलायाञ्चक्र केलायाञ्चकार केलायाञ्चकृप केलायाञ्चकृम। भुविलिटि। केलायां बभूव केलायां बभूवतुः केलायां बभूवुः केलायां बभूविथ केलायां बभूवतुः केलायां बभूव केलायां बभूव केलायां बभूविव केलायां बभूविम। असिलिटि। केलायामास केलायामासतुः केलायामासुः केलायामासिथ केलायामासथुः केलायामास केलायामास केलायामासिव केलायामासिम। लुटि। केलायिता केलायितारौ केलायितारः केलायितासि केलायितास्थः केलायितास्थ केलायितास्मि केलायितास्वः केलायितास्म। लृटि। केलायिष्यति केलायिष्यतः केलायिष्यन्ति केलायिष्यसि केलायिष्यथः केलायिष्यथ केलायिष्यामि केलायिष्यावः केलायिष्यामः। लोटि। केलायतु केलायतात् केलायतां केलायन्तु केलाय केलायतात् केलायतं केलायत केलायानि केलायाव केलायम। लङि। अकेलायत् अकेलायताम् अकेलायन् अकेलायः अकेलायतम् अकेलायत अकेलायम् अकेलायाव अकेलायम। विधिलिङि। केलायेत् केलायेतं केलायेत केलायेः केलायेतं केलायेत केलायेयं केलायेव केलायेम। पुनः वदामि। विधिलिङि। केलायेत् केलायेतां केलायेयुः केलायेः केलायेतं केलायेत केलायेयं केलायेव केलायेम। आशीर्लिङि। केलाय्यात् केलाय्यास्तां केलाय्यासुः केलाय्याः केलाय्यास्तं केलाय्यास्त केलाय्यासं केलाय्यास्व केलाय्यास्म। लुङि। अकेलायीत् अकेलायिष्टाम् अकेलायिषुः अकेलायीः अकेलायिष्टम् अकेलायिष्ट अकेलायिषम् अकेलायिष्व अकेलायिष्म। लृङि। अकेलायिष्यत् अकेलायिष्यताम् अकेलायिष्यन् अकेलायिष्यः अकेलायिष्यतम् अकेलायिष्यत अकेलायिष्यम् अकेलायिष्याव अकेलायिष्याम। इतः अग्रे खेला इति अस्ति। खेला इत्यस्य धातोः तु
वयं रूपाणि अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुत्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते कण्ड्वादिप्रकरणस्य अस्माकं क्रमे एष तत्र द्वितीयः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।